ಶ್ರೀ ಶಿವ ಸಹಸ್ರನಾಮವನ್ನು ಕಲಿತಾ ಇದ್ದೀವಿ ಈಗ ಇನ್ನೇನು ಒಂದು ಎಂಡಿಂಗು ಅಂದರೆ ಕೊನೆಯ ಹಂತಕ್ಕೆ ಬಂದು ತಲುಪ್ತಾ ಇದ್ದೀವಿ ಅಂದರೆ ಈಗಾಗಲೇ ನೂರ ಅರವತ್ತು ಶ್ಲೋಕಗಳನ್ನು ಕಲ್ತಿದ್ದೀವಿ ಈಗ ಮುಂದೆ ತಿಳಿಯೋಣ ಭಕ್ ಹ್ಯನನ್ಯ ಮೀಶಾನಂ ಹ್ಯನನ್ಯ ಮೀಶಾನಂ ಪರಂ ದೇವಂ ಸನಾತನಂ परं देवं सनातनं कर्मणा मनसा वाचा कर्मणा मनसा वाचा भावे नामितते च सः भावे नामितते च सः भक्त्याह्यनन्यमीशानं परं देवं सनातनं कर्मणामनसावाच भावे मितते च सः शयानाचाग्रमाणश्च शयानचाग्रमाणश्च व्रजन्नुपविशंस्तथा व्रजन्नुपविशंस्तथा उन्मिषन्निमिषंश्चैव उन्मिशन्निमिशंश्चैव चिन्तयन्तः पुनः पुनः चिन्तयन्तः पुनः पुनः शयानाचाग्रमाणाश्च व्रजन्नुपविशंस्तथा उन्मिषन्निमिषंश्चैव चिन्तयन्तः पुनः पुनः शृण्वन्तः श्रावयन्तश्च शृण्वन्तश्रावयन्तश्च कथयन्तश्च ते भवं कथयन्तश्च ते भवं स्तुवन्तस्तुयमानश्च स्तुवन्तस्तुयमानश्च तुष्यन्ति चरमन्ति च तुष्यन्ति चरमन्ति च शृण्वन्तः श्रावयन्तश्च कथयन्तश्च ते भवं स्तुवन्त स्तूयमानश्च तुष्यन्ति चरमन्ति च जन्मकोटिसहस्रेषु जन्मकोटिसहस्रेषु नानासंसारयोनिषु नानासंसारयोनिषु जन्तोर्विगतपापस्य जन्तोर्विगतपापस्य भवे भक्तिः प्रजायते भवे भक्तिः प्रजायते ಜನ್ಮಕೋಟಿ ಸಹಸ್ರು ನಾನಾ ಸಂಸಾರೋನಿಷು ಜಂತೋರ್ವಿಗತಪಾಪಸ ಭವೆ ಭಕ್ತಿ ಪ್ರಜಾಯತೆ ಉತ್ಪನ್ನ ಚ ಚ ಭವೆ ಉತ್ಪನ್ನ ಭವೆ ಭಕ್ತಿ ಭಕ್ತಿ ಅಂತ ಬಿಡಿಸ್ಕೊಂಡ್ರೆ ಇಲ್ಲಿ ಅನನ್ಯ ಅಂತ ರೈಟ್ಗೆ ಹೋಗುತ್ತೆ ಅನನ್ಯ ಸರ್ವಭಾವತಃ उत्पन्ना च भवे भक्तिः अनन्या सर्वभावतः भाविनः कारणे चास्य भाविनः कारणे चास्य सर्वयुक्तस्य सर्वथा सर्वयुक्तस्य सर्वथा उत्पन्ना च भवे भक्तिः अनन्या सर्वभावतः भाविनः कारणे चास्य सर्वयुक्तस्य सर्वथा एतद्देवेषु दुष्प्रापं एतद्देवेषु दुष्प्रापं एतद्देवेषु दुष्प्रापं मनुष्येषु न लभ्यते मनुष्येषु न लभ्यते निर्विज्ञानीश्चलारुद्रे निर्विज्ञानिश्चलारुद्रे भक्तिरव्यभिचारिणे भक्तिरव्यभिचारिणे एतद्देवेषु दुष्प्रापं मनुष्येषु न लभ्यते निर्विज्ञानश्चलारुद्रे भक्तिरव्यभिचारिणे तस्यैव च प्रसादेन तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणां भक्तिरुत्पद्यते नृणां येन यान्ति परांसिद्धिं येन यान्ति परां सिद्धिं तद्भागवत चेतसः तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणां येन यान्ति परां सिद्धिं तद्भगवत चेतसः ये सर्वभावानुगताः ये सर्वभावानुगताः प्रपद्यन्ते महेश्वरं प्रपद्यन्ते महेश्वरं प्रपन्नवत्सलो देवः प्रपन्नवत्सलो देवः संसारात् मुद्धरेत् संसारात् तान् समुद्धरेत् समुद्धरेत, ये सर्वभावानुगताः प्रपद्यन्ते महेश्वरं प्रपन्नवत्सरो देवः संसारात् तान् समुद्धरेत् एवमन्ये विकुर्वन्ति एवमन्ये विकुर्वन्ति देवास्संसारमोचनं देवा संसारमोचनं मनुष्याणमृते देवं मनुष्याणामृते देवं नान्याशक्तितपोबलं नान्याशक्तिस्तपोबलम् एवमन्ये विकुर्वन्ति देवाः संसारमोचनं मनुष्याणमृते देवं नान्याशक्तिस्तपो बलम् इति तेनेन्द्रकल्पेन इति तेनेन्द्रकल्पेन भगवान् सदसत्पतिः कृत्तिवासास्तु तकृष्ण कृत्तिवासास्तु तकृष्ण तण्डिना शुभबुद्धिना तण्डिना शुभबुद्धिना इति तेनेन्द्रकल्पेन भगवान् सदसत्पतिः कृतिवासास्तु तण्डिना शुभबुद्धिना